ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिभू सर्वतः स्थित्वा प्रतिष्ठदशाङ्कुरम् पुरुष एवेदघ्नो सर्वं जगभूतं दश भाव्यम् उदानि तत्त्वशेषानो जदन्नेनातिरोहति एतावानश महिमातो जायाश्च पूरुकः पादोश विश्वाभूतानि कृपा तस्यामृतं दिवि त्रिपादोर्ध्व उदैत्पुरुकः पादोषेहा भवत पुनः ततो विक्रमशासनानशने अधि ततो विराड जायत विराजो अधिपूरुकः स जातो अत्यरिष्यत पश्चात् भूमिमथो पुरः तस्माज्जज्ञा सर्वभूतः संवृतं बृहदाज्यम् पशुंस्ताचकरे वायव्यानारण्या काम्याश्चजे तस्माज्जज्ञा सर्वभूतविचः कामानि जगनीरे छन्दागुंसि जगनीरे तस्माद्यजूतसमादजायत तस्मादस्वा अजायन्त जे केचोभयादतः गावोह जगनीरे तस्माज्जाता अजावयः तं यज्ञं बर्हिति प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिकयशजे यत्पुरुषं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्यासेत्यन् बाहु किमोरुपादा उच्येते ब्राह्मणोश्च मुखमासीत् बाहु राजन्यः कृतः ऊरु तदश जलवैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जात चक्षोः सूर्यो अजायत श्रोत्राद्वायुष्य प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगो शेष्णोऽधोः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रान् तथा लोकान् अकल्पयन् यत्पुरुषेण हविका देवा यज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीक्म इद्मः शरद्धविः सप्ताशासन्मरिधयश्रीः सप्तसमिदः कृताः देवा जगद्गं तन्वानाम् अभग्नन् पुरुखं पशुम् यज्ञेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमान्यासन् देहनातं महिमानः स चन्द्रजत्र पूर्वे साध्याः सन्ति देवाः। ॐ नमः शिवाय। ॐ वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे